अभिवादये अहमस्मि गवीषद् द्विवेदी। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखवार्ताः। भाजपादलस्य राष्ट्रियाध्यक्षत्वेन नितिननवीनस्य नाम्नः औपचारिकी घोषणा अद्य जायेत। निर्विरोधं निर्वाचितः सर्वतः युवा राष्ट्रियाध्यक्षः अस्ति असौ। दावोस इत्यत्र प्रवर्तमाने विश्वार्थिकमञ्चीये उपवेशने अनेकेषु महत्त्वपूर्णेषु प्रकरणेषु चर्चा जायमाना। भारतं स्वीयां दृढाम् उपस्थितिं तत्र अङ्कयति। कृत्रिमबुद्धिमत्ता सम्बद्धे विशेषसत्रे अद्य केन्द्रीयमन्त्री अश्विनी वैष्णवः भवेत् उपस्थितः। राज्यसभायाः एथिक्स कमिटी इत्येतस्याः समितेः उपवेशनम् अद्य उच्चसदनस्य सदस्येभ्यः आचारसंहितायाः समीक्षायाम् अग्रे प्रवर्तित चर्चा। अफगानिस्तान देशस्य राजधान्यां काबुल नगरे उपाहारगृहे विस्फोटाक्रमणम् एकं चीनदेशीयं नागरिकं समेत्य 7 जनानां मृत्युः, नैके च व्रणिताः। इस्लामिक स्टेट आर्म्ड समूहेन स्वीकृतम् आक्रमणस्य दायित्वम्। ऐषमः खेलो इंडिया विंटर गेम्स इत्येतासां क्रीडानां समारम्भः लेह इत्यत्र। सहस्राधिकाः पुरुषक्रीडकाः महिलाक्रीडिकाश्च कुर्वन्ति सहभागिताम्। भाजपादलस्य कृते ह्यस्तनं दिनम् अति विशिष्टम् अवर्तत। सङ्घटननेतृत्वपरं दायित्वं युवा प्राप्नोति इति निर्णयः स्पष्टः जातः। दलस्य कार्यकार्यध्यक्षः नितिननवीनः भाजपादलस्य अध्यक्षपदाय नामाङ्कनपत्रं पुरपूरितवान्। तदीयप्रस्तावकेषु भाजपादलीयाः शीर्षनेतारः प्रधानमन्त्री मोदी, अमितशाहः, राजनाथसिंहः च सम्मिलिताः आसन्। नितिननवीनस्य सर्वाणि अपि 37 संख्याकानि नामाङ्कनपत्राणि विध्यनुगुणं योग्यानि प्राप्तानि। तस्य च विरोधे एकमपि नामाङ्कनं न प्रविष्टम् अभवत्। परिणामतः भाजपादलस्य अध्यक्षत्वेन नितिननवीनस्य नाम्नः औपचारिकी घोषणा अद्य जायेत। अवधातव्यं यत् भाजपादले राष्ट्रियाध्यक्षत्वेन निर्वाचितः असौ सर्वथा युवा 12 क्रमिकः च अध्यक्षः भवेत् इति। केन्द्रीय कृषि ग्रामीण विकास मंत्री शिवराज सिंह चौहानः उक्तवान् यत् प्रधानमन्त्रिणः मोदिनः नेतृत्वे 25 कोटि संख्याकाः जनाः निर्धनश्रेणीतः बहिः आनीताः। जीरामजी इति विधिम् आलक्ष्य पत्रकारवार्तायां केन्द्रीयमन्त्री शिवराज सिंहः कांग्रेस दलम् आलक्ष्य वाक्प्रहारं कृतवान्। असौ उक्तवान् यत् कांग्रेस दलं जनसञ्चारमाध्यमेषु कृत्रिमप्रज्ञाप्रविधिना मिथ्या विषयान् उपस्थाप्य देशे भ्रमम् उत्पादयति इति। ऑल इंडिया कांग्रेस कमेटी ने सोशल मीडिया में ये चिट्ठी डाली है। इसमें सिग्नेचर हैं कांग्रेस के अध्यक्ष मल्लिकार्जुन खड़गे जी के और नेता प्रतिपक्ष श्री राहुल गांधी जी के। ये पूरा झूठ का, फरेब का प्रमाण है कांग्रेस के। सच बात ये, कांग्रेस ने अपना आइडिया, आइडियोलॉजी और आइडियल तीनों छोड़ दिए। केन्द्रीय मंत्री शिवराज सिंह तत्रैव उक्तवान् यत् विकसितभारतं जीरामजी इत्येतेन विधिना 100 दिनानाम् अपेक्षया कार्यप्राप्तेः सपादैक-100 दिनात्मिकी प्रत्याभूतिः आप्ता भवति इति। मैं आज आरोप लगा रहा हूं, राहुल गांधी जी, मल्लिकार्जुन खड़गे जी, आपने अधिकार दिया था लेकिन केवल कागजी अधिकार। उन्होंने कहा कि मनरेगा से 10 करोड़ संपत्तियां बनी, उनमें से 8.5 करोड़ हमने बनाई।
सामाजिकान्तर्जालफलकेषु जीरामजी इत्याख्यं विधिम् आलक्ष्य भ्रामकं निरूपणं प्रसार्यमाणमस्ति। एतद् भ्रामकनिरूपणानुसारेण जीरामजी इत्यनेन विधिना देशस्य चिह्निताः एव कतिपयाः ग्रामाः वृत्यवसरान् प्राप्नुयुः। वस्तुतः एतत् निरूपणं भ्रामकमस्ति इति PIB फैक्ट चेक किंवा पत्रसूचनाभिकरणतथ्यपरीक्षणम् इत्येतेन प्रकल्पेन सर्वतः सम्प्रकाशितमस्ति। एवं निकषे परीक्षणे सति किम् अतथ्यं किं च तथ्यम् इति सुस्पष्टं जातमस्ति। विकसितभारतं जीरामजी इत्येषः विधिः देशस्य सर्वेभ्यः ग्रामवासिभ्यः समानावसरान् प्रददाति इति। राज्यसभायाः एथिक्स कमिटी इत्येतस्याः समितेः उपवेशनम् अद्य भवेत्। उच्चसदनस्य सदस्येभ्यः आचारसंहितायाः समीक्षायाम् अग्रे चर्चा प्रवर्तेत इति सूचना आप्ता अस्ति। स्विट्जरलैंड देशस्य दावोस इत्यत्र प्रवर्तमाने विश्वार्थिकमञ्चीये उपवेशने अनेकेषु महत्त्वपूर्णेषु प्रकरणेषु चर्चा जायमाना अस्ति। भारतं तत्र स्वीयां दृढाम् उपस्थितिम् अङ्कयति। तत्रैव कृत्रिमबुद्धिमत्ता सम्बद्धे विशेषसत्रे अद्य केन्द्रीयमन्त्री अश्विनी वैष्णवः सम्मिलितः भवेत्। पोलैंड देशस्य उपप्रधानमन्त्री अथ विदेशमन्त्री च रादोस्लाव सिकोर्स्की इत्येषः गतदिने नवदिल्ल्यां विदेशमन्त्रिणं डॉ एस जयशंकरं मिलितवान्। अत्रावधौ द्विपक्षीयहितेषु अथ रणनीतिकसहभागितायां पारस्परिकी चर्चा जाता। मेलनानन्तरं विदेशमन्त्री डॉ एस जयशंकरः उक्तवान् यत् भारत पोलैंड देशयोः मिथः पारम्परिकरूपेण निहिताः सम्बन्धाः अतिप्राचीनाः सन्ति इति। केंद्रीय मंत्री मनोहर लाल खट्टरः नवदिल्ली स्थिते भारतीय प्रौद्योगिकी संस्थाने केंद्रीय विद्युत विनियामकायोगस्य अथ ग्रिड इंडिया इत्येतस्य सेंटर ऑफ एक्सीलेंस इत्याख्यस्य उत्कृष्टता केन्द्रस्य उद्घाटनं कृतवान्। केन्द्रीयमन्त्री एतस्मिन् अवसरे प्रतिपादितवान् यत् गते वित्तीयवर्षे देशस्य सर्वेषु वितरणसमवायेषु आहत्य 27,000,कोटिरूप्यकसमन्वितः लाभः दृष्टिङ्गतः। एतेन साकमेव असौ कथितवान् यत् संसदः आगामिनि अर्थसङ्कल्पनासत्रे विद्युदधिनियमे संशोधनेन सह सम्बद्धं विधेयकं प्रस्तोष्यते इति। अब हमारे सब डिस्कॉम्स का मिला करके हालांकि 50 के लगभग डिस्कॉम्स हैं, उसमें अभी भी कुछ घाटे में है, लेकिन ओवरऑल अब 2700 करोड़ रुपए का लाभ हुआ है, जो पिछले साल यानी 23-24 में जो 25,000 करोड़ रुपए के घाटे में था। अभी हम अगले बजट सेशन में इलेक्ट्रिसिटी जो एक्ट है उसमें एक अमेंडमेंट ला रहे हैं। उस अमेंडमेंट में कुछ बंधन और हो जाएंगे उनके ऊपर, ताकि घाटे की ओर न बढ़ें, साथ साथ डिस्कॉम्स को पैसा पूरा मिलता रहे और वो जो घाटे के जितने इश्यूज हैं उसमें एक प्रकार सस्पेंडमेंट के माध्यम से ठीक करेंगे। केंद्रीय वन पर्यावरण मंत्री भूपेन्द्र यादवः नवदिल्ल्यां राष्ट्रीय वन्यजीव बोर्ड इत्येतस्य स्थायी समित्याः 88तमस्य उपवेशनस्य अध्यक्षतां कृतवान्। उपवेशने सार्वजनिकोपयोगितायाः अथ रणनीतिकमहत्त्वानां प्रस्तावेषु अपि विचाराः समुपस्थापिताः अभवन्। प्रभाविनिरीक्षणार्थं क्रियान्वयन नीतिप्रक्रियायाः चापि समीक्षा तत्र विहिता। एतस्मिन् उपवेशने स्थायी समित्या 2070-90-तमवर्षीयस्य वन्यजीवसंरक्षणाधिनियमस्य प्रावधानानाम् अन्तर्गतं संरक्षितक्षेत्राणि, वन्यजीवाभयारण्यानि अथ पर्यावरणसंवेदनशीलक्षेत्राणि निकषा स्थिताभिः सार्वजनिकोपयोगिसेवाभिः अथ रक्षावश्यकताभिः सम्बद्धेषु 70 प्रस्तावेषु विचाराः प्रकटिताः। अफगानिस्तान देशस्य राजधान्यां काबुल नगरे उपाहारगृहे विस्फोटाक्रमणम् एकं जातम्। दुरापादिते तस्मिन् आक्रमणे एकं चीनदेशीयं नागरिकं समेत्य 7 जनानां मृत्युः अभवत्। तत्रैव अनेके जनाः व्रणिताः सन्ति। तावत् इस्लामिक स्टेट आर्म्ड इत्येतेन समूहेन एतस्य आक्रमणस्य दायित्वं स्वीकृतम्। प्रवर्तमाने माघमेलके प्रयागराजस्थे संगमतटे श्रद्धालवः तीर्थे अतिमात्रम् अवगाहनं कुर्वन्ति। ब्राह्मे मुहूर्ते एव श्रद्धालवः आस्थायाः अवगाहनं समारभन्ते। संगमतटं समेत्य अन्येषु तटेषु अपि पवित्रावगाहनं क्रियमाणमस्ति।
एतस्य मेलकस्य धार्मिकमहत्त्वमालक्ष्य प्रशासनेन व्यापकप्रबन्धाः तत्र कृताः सन्ति। घट्टेषु सुरक्षाव्यवस्था दृढा अस्ति। सहैव संख्यानियन्त्रणार्थं यातायातप्रबन्धनार्थम् आपत्सेवाभ्यः च विशेषव्यवस्था प्रशासनेन समुपकल्पिता अस्ति। ऐषमः खेलो इंडिया विंटर गेम्स इत्येतासां क्रीडानां समारम्भः अद्य प्रभृति लेहनगरे जायेत, यत्र 1,000,000-संख्याकाः क्रीडकाः क्रीडिकाश्च भागं भजेयुः। तावदेतस्याः प्रतियोगितायाः समापनम् अस्य मासस्य 26तमे दिनाङ्के भविष्यति। तत्रैव उद्घाटनसमारोहः अद्य अपराह्णे भवेत् इति। एतत् हि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन्मङ्गलं भूयात्।